अस्तु, अद्यतनविषयः वर्गकर्म इति. गतकक्ष्यायां सङ्क्रमणं विषमकर्म, अनन्तरं चित्रभानुकृतम् एकविंशतिप्रश्नोत्तरम् इति त्रयः विषयाः. वस्तुतः सङ्क्रमणम् इत्युक्ते संसर्गः इति वदति. संसर्गः इत्युक्ते सङ्ख्याद्वयम् एकत्र अस्ति, एकत्र स्तः, द्वौ अङ्कौ इत्युक्ते तयोः योगः कः वियोगः कः इति केवलं तावदेव दत्तं. ततः सङ्ख्याद्वयम् अस्माभिः गणनीयम् इति संसर्गः. इत्युक्ते पृथक्करणम् अस्माकं कार्यं, सङ्ख्ययोः पृथक्करणम् अस्माकं कार्यं. तर्हि किं दत्तं? तयोः द्वयोः अपि योगः दत्तः, वियोगः दत्तः इति सङ्क्रमणम् इति भास्कराचार्येण उच्यते. विषमकर्म तु किम् अस्ति? तयोः वियोगः अथवा योगः दीयते, अनन्तरं तयोः वर्गभेदः अथवा वर्गवियोगः. ए स्क्वयर् मैनस् बि स्क्वयर् इति यदुच्यते, तस्य तु वर्गभेदः इति उच्यते, अथवा वर्गान्तरम् इति उच्यते. तादृशपदानि सन्ति. अतः वर्गभेदः दत्तः, केवलं भेदः दत्तः इति चेत् कथम् इति विषमकर्म इति तस्य नाम. एतत् केवलम् एतादृशसङ्ख्याः एव किमर्थं तत्र भवेत्? तत्तु एकविंशतिधा भवितुम् अर्हति इति चित्रभानुनाम्ना एकेन गणकेन उक्तम्. अतः ते प्रकाराः के के इति किञ्चिदिव तत्र उपस्थापितम्. या सञ्चिका प्रेषिता तत्र तु इतोपि किञ्चित् अधिकविवरणम् अस्ति, किञ्चित् एकं चित्रम् अधिकं तत्र स्थापितं वर्तते. अद्य वर्गकर्म इति तद्वदेव किञ्चित् अग्रे एकं कर्म. किम् अस्ति इत्युक्ते तत्र किञ्चित् क्रमपरिवर्तनं कृतम्. उद्देशकः कः इति प्रथमं स्थापितः मया, अनन्तरं तस्य समाधानं किम्. वस्तुतः ग्रन्थानुगुणं पश्यामश्चेत् समाधानं प्रथमं दत्त्वा अनन्तरम् उद्देशकं पृच्छति. उद्देशकः अस्ति ग्रन्थे. अस्तु, अत्र कः प्रश्नः? राश्योर्ययोः कृतिवियोगयुति निरेके मूलप्रदे प्रवदतौ मम मित्र यत्र क्लिश्यन्ति बीजगणिते पटवोऽपि मूढाः षोडोक्तगूढगणितं परिभावयन्तः. अत्र अन्वयः सरलपद्यमेव अस्ति. अन्वयः अस्ति मम मित्र, ययोः राश्योः, द्वौ राशि, ययोः राश्योः कृतिवियोगयुति, द्विवचनमस्ति अत्र, कृतिवियोगयुति निरेके मूलप्रदे तौ वद. यत्र षोडोक्तगूढगणितं परिभावयन्तः बीजगणिते पटवः अपि मूढाः क्लिश्यन्ति. भूत्वा इति अध्याहार्यम्. अत्र किं वदति? ययोः राश्योः कृतिवियोगयुति. कृतिवियोगयुति इत्युक्ते अत्र द्विवचनमस्ति. अत्र कृतिवियोगः इति एकः, कृतियुतिः इति द्वितीयः अङ्कः. प्रथमः अङ्कः कृतिवियोगः, द्वितीयः अङ्कः कृतियुतिः इत्युक्ते कृतियोगः. वियोगः वियुतिः समानम्, योगः युतिः समानम्. अतः कृतिवियोगयुति इति. कृतिवियोगः प्रथमः, कृतियोगः द्वितीयः, अथवा कृतिवियुक्तिः वियुतिः प्रथमा, कृतियुतिः द्वितीया इति. तत्र लिङ्गानुसारं वदामि तावदेव. निरेके, निरेके इत्युक्ते सामान्यतया मैनस् वन् इति अधुना यदुच्यते. निरेकः, निरेका, एक एकं नास्ति तत्र, एकस्य शोधनं कर्तव्यम् इति चेत् निरेक, निरेकः. तत्र द्विवचनं निरेके. मूलप्रदे तौ वद. मूलप्रदः इत्युक्ते मया अत्र लिखितं, पश्यन्तु. तस्मात् पूर्वम् एतत् किम् इति पश्यामः. यदि महद्राशिः इति एकम् अस्ति, म इति अहं वदामि, अल्पराशिः अ इति वदामि. अत्र किं वदति? कृतिवियुतिः निरेका.
अत्र एतदुक्तं कृतिवियोगयुति इत्यत्र अङ्कद्वयमस्ति, कृतिवियुतिः कृतियुतिः इति अङ्कद्वयम्, अतः प्रथमं कृतिवियुतिः लिखितं लिखिता, कृतियुतिः द्वितीयं लिखिता अत्र द्वितीयस्थाने, निरेके इति तत्रापि द्विवचनम्, अतः निरेका निरेका उभयत्र योजनीयम्। एतस्य अर्थः कः? कृतिवियुतिः निरेका। कृतिवियुतिः इत्युक्ते अङ्कद्वयं तयोः कृति, कृतिः कृतिः इत्युक्ते वर्गः, कृतिः वर्गस्य पर्यायपदम्, अतः कृति म इत्यस्य कृतिः, अ इत्यस्य कृतिः, तयोः वियुतिः इत्युक्ते प्रथमा द्वितीयः शोधनीयः इति एतावत्पर्यन्तम् आगच्छति। अनन्तरं निरेका इत्युक्ते अत्र माइनस् वन् इति यद् लिखितं तत्। एवं कृतियुतिः इत्युक्ते कृति कृति प्रथमकृतिः द्वितीयकृतिः तयोः योगः, युतिः इत्युक्ते योगः, पुनः निरेका, अतः माइनस् वन् इति भवति। अतः अत्र अङ्कद्वयम् अस्माभिः गणनीयं, प्रथमं तु एतादृशरूपं धरति, द्वितीयं तु एतादृशरूपं धरति इति चिन्तयामः। इदानीम् अत्र प्रश्नः कः इत्युक्ते, ययोः राश्योः इत्युक्ते म च अ च, ययोः राश्योः कृतिवियोगयुति निरेके इत्युक्ते प्रथममेतद् द्वितीयमेतद्, एतौ द्वौ मूलप्रदे, मूलप्रदः इत्युक्ते मूलप्रदे भवतः इति अत्र लिखितं, मूलप्रदः मूलं प्रददाति इति मूलप्रदः इत्युक्ते वर्गाङ्कः, मूलं दातुं शक्नोति इत्युक्ते इदानीं यदि द्वौ इति अथवा द्वे इति स्वीकुर्मः, द्वितयं नंबर टु, मूलप्रदः नास्ति यतोहि रूट् टु इति यद् उच्यते तद् तु सामान्यतया भिन्नाङ्कः अभिन्नाङ्कः न भवितुम् अर्हति, सामान्यतया आङ्ग्लभाषायाम् इर्रेशनल् इति यद्वदामः, इर्रेशनल् न भवेत्, अभिन्नाङ्कः भवेत् अथवा भिन्नाङ्कः भवेत् तावदेव, तथा अस्ति चेदेव मूलप्रदः इति अत्र निर्देशः। अतः मूलप्रदः नाम मूलं प्रददाति इति मूलप्रदः, अत एव चत्वारि नव केवलम् अभिन्नाङ्कः एव भवेदिति नास्ति, अत्र पञ्चविंशति षोडशभागाः, एकोनपञ्चाशत् पञ्चविंशतिभागाः इत्यादयः अङ्काः अपि योजिताः यतोहि तत्र पश्यन्तु लवः अपि वर्गाङ्कः मूलप्रदः इत्युक्ते अत्र लवः अपि मूलप्रदः, छेदः अपि मूलप्रदः, अतः तादृश अंशः अथवा लवः अस्ति, अंशात्मकः अङ्कः अस्ति, भिन्नाङ्कः अस्ति चेदपि सः उत्तररूपेण मन्यते। अस्तु, इदानीं किं भवेत्? राशिद्वयम् अस्माभिः वक्तव्यं, ययोः कृतिवियोगयुति निरेके मूलप्रदे, म च अ च वक्तव्यं, यतः कृतिवियुतिः निरेका इति अयमङ्कः, कृतियुतिः निरेका इति अयमङ्कश्च मूलप्रदः, दीस् टु शुड् बि स्क्वयर् नम्बर्स्, तावदेव। स्क्वयर् नम्बर्स् नाम अभिन्नाङ्कः अपि भवितुमर्हति, भिन्नाङ्कः अपि भवितुमर्हति इति प्रश्नः। किन्तु अत्र किं वदति, अयमेव प्रश्नः, किन्तु यत्र षोडोक्तगूढगणितं, षोडा उक्तम् इत्युक्ते प्रायः कुत्रचित् लिखितं यत् तत्र योगः वियोगः, अनन्तरं गुणनं भागहारः, मूलं वर्गः वर्गमूलम् इति वा, षड् कर्माणि इति वक्तुं शक्यते, अन्यथा अन्य वर्गप्रकृतिः इति अनन्तरम् आगच्छति, तान्यपि कृत्वापि एतादृशेषु प्रश्नेषु मुह्यन्ति इति तस्य अभिप्रायः। अतः कथञ्चित् सामान्यगणितं सम्यक् ज्ञातं चेदपि, अतः यत्र षोडोक्तगूढगणितं, गूढगणितं नाम गूढतया उक्तानि तत्त्वानि ज्ञात्वापि, परिभावयन्तः अपि इति स्वीकर्तव्यं, गणितं परिभावयन्तः, बीजगणिते पटवः अपि, बीजगणितं नाम अधुना अल्जिब्रा इति यदुच्यते बीजगणितं, बीजगणिते पटवः अपि
मूढाः क्लिश्यन्ति, मूढाः भूत्वा क्लिश्यन्ति एतादृशेषु प्रश्नेषु उद्देशकेषु इति स्वयं भास्कराचार्यः वक्ति. तर्हि अस्य उत्तरं कथम् आनेतव्यम् इत्युक्ते, अत्र स्वयं वक्ति, एतस्य उपपत्तिः न प्रदर्श्यते अधुना, किन्तु भवद्भिः द्रष्टुं शक्यते. वर्गकर्म: इष्टकृतिरष्टगुणिता व्येका दलिता विभाजितेष्टेन एकस्यादस्य कृतिर्दलिता सैकापरो राशिः रूपं द्विगुणे क्षम्यतां रूपे द्विगुणेष्टहृतं शेष्टं प्रथमोऽथवा अपरो रूपम् कृतियुति वियुति व्येके वर्गौ स्यातां ययो राश्योः. तत् अत्र द्विधा प्रदर्शयति. एकम् अत्र प्रदर्शितं मया, अपरं भवद्भ्यां भवद्भिः द्रष्टव्यं किम् इति. एकं तु एवम् अस्ति, इष्टकृतिरष्टगुणिता, अस्य अन्वयः न लिखितः किन्तु क्रमशः पश्यामश्चेत् अवगम्यते. इष्टकृतिरष्टगुणिता, इष्टम् इति एकं कल्पनीयं. वस्तुतः आधुनिके दिने अस्माभिः पारामेट्रिक् सोल्यूशन् इति उच्यते, इत्युक्ते एक्स् ईक्वल् टु टि, वै ईक्वल् टु टि स्क्वयर् इति चेत् टि इति एकं पारामीटर्, तद्द्वारा एक्स् अण्ड् वै दीयते चेत् पारामेट्रिक् सोल्यूशन्. तद्वदेव प्रायशः तथैव दृश्यते. अस्तु, इष्टम् इति एकं कल्पयामः, इष्टं य इति अहम् अत्र स्थापयामि. इष्टकृतिरष्टगुणिता, इष्टकृतिः इत्युक्ते इष्टवर्गः, कृतिः इत्युक्ते वर्गः, मया पूर्वम् उक्तं कृतिः वर्गः पर्यायपदे, एवमेव वर्गमूलं पदम् इति एते पदे पर्यायपदे. वर्गमूलम् इति एकं पदम्, अनन्तरं पदम् इति एकं पदम् अथवा शब्दः इति वदामः. प्रथमशब्दः अस्ति वर्गमूलं, द्वितीयशब्दः अस्ति पदम्, एतौ द्वौ अपि पर्यायशब्दौ इत्यपि मनसि स्थापनीयम्. अत्र तु कृतिः, इष्टकृतिः अस्ति, इष्टस्य कृतिः वर्गः इति अत्र वर्गः लिखितः मया. इष्टकृतिः अष्टगुणिता, अष्टगुणिता अष्टेन गुणिता. व्येका, व्येका इत्युक्ते एकं ततः शोधितं, माइनस वन, वियुक्तं एकम् इति व्येका. अनन्तरं दलिता, दलिता इत्युक्ते एवं साक्षात् तस्य दलनं, तत् दलितम् अभवत् इति. एतत् दलित, दलित् इति नाम आधुनिक काले तु बहु प्रसिद्धं जातं, प्राचीनभारते तादृशं नाम नासीत्, आधुनिकनाम अस्ति तत्. तद् किञ्चित् प्राचीनम् इतिवत् तस्य प्रदर्शनं कर्तुं संस्कृतनाम किञ्चित् अत्र स्थापितमस्ति, दलितानाम् इत्यादीनां विषये. अत्र तु दलितम् इत्युक्ते स्प्लिटिङ्ग् इति भवति. पाकशास्त्रे अपि अस्ति, पाकशास्त्रे यदा शाकस्य कर्तनम् इति अधुना वदामः, अथवा तद् दलितम् इति उच्यते, लैक् स्लैस्ड् अथवा कट् इत्यस्मिन् अर्थे. अस्तु, अत्र तु सर्वत्र मया दृष्टम् एतावत्पर्यन्तं, दलितं, दलिता इत्युक्ते बै टु अर्धभागः इत्येव अर्थः. अतः दलिता, पूर्वं यत् प्राप्तं तद् दलितम्. अनन्तरम् अतः इष्टकृतिरष्टगुणिता, व्येका, व्येका इति अति अद्भुतमस्ति, अतीवसङ्क्षेपरूपेण माइनस् वन् वक्तुं शक्यते, तथा कथं माइनस् टू त्री अपि वक्तव्यम् इति मया अपि चिन्तनीयम्. व्येका, दलिता, विभाजिता अष्टेन, पूर्वं यत् प्राप्तं तत् पुनः सा विभाजिता, क्षम्यताम् अष्टेन नास्ति, इष्टेन, विभाजितेष्टेन, विभाजिता इष्टेन. अतः पुनः यका य इति यदिष्टम् अस्ति तेनैव पुनः विभाजनं कर्तव्यं, पुनः अत्र छेदे अपि य आगच्छति. एकस् स्यात् इत्युक्ते प्रथमः स्यात्, अतः क इति मया अत्र स्थापितं, जस्ट् सम् नोटेशन्, क एकः राशिः स्यात्. अस्तु, अग्रे अग्रिमराशिः कः इति
स्याद् अस्य कृतिर् दलिता सैकापरो राशिः पूर्वं यद् प्राप्तं पूर्वसोपाने क इति अस्य इत्युक्ते अस्य एव क क इत्यस्य कृतिः अस्य कृतिः कृतिः इत्युक्ते वर्गः दलिता कृतिः दलिता दलिता इत्युक्ते पुनः बैटु दलिता सैका सैका ओ क्षम्यताम् अत्र दोषः जातः सैका इत्युक्ते प्लस् वन् सा एका अतः प्लस् अत्र दोषः अस्ति प्लस् भवेत् तत्र अतः सैका ख इति अपरः राशिः अस्तु इदानीं किम् अत्र एवम् एकम् उत्तरं दत्तं सामान्यतया इष्टं यत्किमपि भवतु तद् किमपि कल्पयित्वा यदि क एवम् आनीयते पुनः क इत्यस्मात् ख एवम् आनीयते अत्र तु योगः आनीयते तर्हि तयोः योगः न तयोः पूर्वं किं पृष्टमस्ति भास्कराचार्येण एवं पृष्टमस्ति तयोः कृतिवियोगयुति कृतिवियोगः निरेकः कृतिवियोगः निरेकः एतौ द्वौ अपि वर्गाङ्कौ भवतः इति एतत् कथम् इति एकम् उदाहरणं पश्यामः इष्टं यदि अर्धम् इति स्वीक्रियते तर्हि क किं भवति इष्टस्य वर्गः अनन्तरम् अष्टगुणितः व्येकः अनन्तरं दलितः अनन्तरम् इष्टेनैव पुनः विभाजितः एवं तस्य सरलीकरणं कृत्वा एकम् इति ख क प्रथमाङ्कः प्राप्यते क एकम् ख तु क इत्यस्य वर्गः क कृतिः दलितः सैकः अत्र एवं क्रियते चेत् अत्र सार्धैकम् इति प्राप्यते अस्तु एतत् कार्यं करोति वा इति कथं द्रष्टव्यम् अत्र पश्यतु तयोः कृतियोगः व्येकः करणीयः अत्र तु एतयोः कृतियोगं कृत्वा व्येकम् अपि कार्यं कृत्वा तत्र किं भवति नवदल नास्ति नवपादाः इति भवन्ति एषा संख्या वर्गसंख्या इट्स् अ स्क्वायर् नम्बर् यतोहि अस्य पदं तु प्राप्तुं शक्यते साक्षात् भिन्नाङ्क एव किन्तु पदं प्राप्तुं शक्यते एवम् अधुना वर्गभेदः व्येकः तस्य गणनां कुर्मः अत्र तु नवपादाः अनन्तरम् अत्र तु पुनः एकमेव अस्ति अतः व्येकः पुनः व्येकः तु पूर्वस्मादेव अतः एतत्तु पादः इति आगच्छति अयम् अङ्कः अपि वर्गाङ्कः एव यतोहि अस्य पदं तु अर्धं वयं जानीमः तत् अतः पूर्वं यदुक्तम् अत्र क अनन्तरं ख इष्टं यत्किमपि कल्पयित्वा यदि एतादृशगणना क्रियते तर्हि तत्र कृतिवियोग वियोगः निरेकः कृतियोगः अत्र तु कृतियोगः क्षम्यतां कृतियोगः निरेकः कृतिवियोगः निरेकश्च वर्गाङ्कौ भवतः इति यथापूर्वम् अत्र उत्तरम् इष्टं यत्किमपि कल्पयितुं शक्यते किन्तु अत्र अर्धं तु किञ्चित् सरलं जातं यदि इष्टं द्वे इति कल्पितं तर्हि क ख च एवं भवतः अनन्तरं तयोः एतादृश कृतिवियोगयुति निरेके तु एतादृशदीर्घ अङ्काः भवन्ति किन्तु तथापि अत्र अयम् अङ्कः तु मूलप्रदः अङ्कः एव यतोहि अस्य पदं साक्षात् एवं गणयितुं शक्नुमः पुनः एतदपि अस्ति मूलप्रदः एव यतोहि अस्य पदम् एवं गणयितुं शक्नुमः इष्टं यत्किमपि स्यात्
इष्टम् अर्धम् इष्टं द्वे इति एतद्वयमपि क्रियाक्रमकर्यामेव प्रदर्शितमस्ति. अस्तु, अत्र इतोपि एकम् अस्ति, एतत् किम् इति भवद्भिः वक्तव्यम्. रूपं द्विगुणे अष्ट, द्विगुणेष्टहृतं द्विगुण इष्ट, रूपं द्विगुणेष्टहृतं श्रेष्ठं प्रथमः अथवा अपरौ रूपम् इति तृतीयपादे इति न वक्तव्यं, द्वितीयश्लोकस्य प्रथमार्धः इति वक्तव्यम्. प्रथमार्धे, द्वितीयश्लोकस्य प्रथमार्धे इतोपि एकम् उत्तरं दत्तं, वन् मोर् सोल्यूशन् टु दिस् प्राब्लम्. तत् किम् इति भवद्भिः लिखित्वा प्रेषणीयं, गृहकार्यं तदस्ति. चतुर्थे किमपि नास्ति, कृतियुति वियुति व्येके वर्गौ स्यातां ययोराश्योः इति तस्य एव उत्तरं ददाति. तस्य वस्तुतः कस्य उत्तरं ददाति इति अत्र एतस्मिन् अर्धे प्रथमश्लोके यद् उत्तरं दत्तं तद् मया अत्र प्रदर्शितं. द्वितीयश्लोके प्रथमार्धे इतोपि एकम् उत्तरं प्रदर्शितं, तत् किम् इति एव अन्वेष्टव्यं. तदेकं भवतु, तत् करणीयम्. इतोपि एकम् उत्तरं ददाति एतस्यैव उद्देशकस्य, किं तद् इत्युक्ते वर्गकर्म, पुनः वर्गकर्म एव अनुवर्तते अत्रापि. इष्टस्य वर्गवर्गो घनश्च तावष्टसङ्गुणौ प्रथमः सैको राशि स्यातामेवं व्यक्तेथवा व्यक्ते. अत्र किं वदति, इष्टं पुनः पूर्ववद् य इति अहं स्थापयामि. इष्टस्य वर्गवर्गो, वर्गः इत्युक्ते वयं जानीमः, तस्यापि वर्गः इत्युक्ते रेस् टु द पवर् फोर् इति भवति. अतः अत्र रिक्तस्थानं न भवेत् कथञ्चित् एवं जातम्. इष्टस्य वर्गवर्गः इति एकमेव पदं, षष्टि तत्पुरुषसमासः, वर्गस्य वर्गः. इष्टस्य वर्गवर्गः किं भवति, चतुरुद्धृतं य, अतः य रेस् टु फोर् इति यदुच्यते तत्. अस्तु, अतः इष्टस्य वर्गवर्गः प्रथमं. घनश्च, इष्टस्य घनं, घनः अत्र स्थापितः मया. अस्तु, अतः इष्टस्य वर्गवर्गः एकत्र स्थापितः, इष्टस्य घनः अपरत्र स्थापितः. तावष्टसङ्गुणौ, तावष्टसङ्गुणौ, तौ अष्टसङ्गुणौ, सङ्गुणौ इत्युक्ते अष्टहतौ इत्येव अर्थः, अष्टगुणितौ इति अर्थः. तौ अष्टसङ्गुणौ, यद् अत्र लिखितं तदपि अष्टगुणितं जातं, यद् अत्र लिखितं तदपि अष्टगुणितं जातं, यतोहि द्वौ अपि. तौ अष्टसङ्गुणौ. अनन्तरं प्रथमः सैकः, केवलं प्रथमः, प्रथमः इत्युक्ते इदं प्रथमः इत्युक्ते ययोः राश्योः अस्माभिः इदानीम् अन्वेषणं क्रियते, तत्र प्रथमः सैकः. सैकः नाम एतावत्पर्यन्तं यत्कृतं तत्र एतस्य स्थापनम्, अनन्तरम् एकेन योगः कार्यः, सैकः इत्यस्य स एव अर्थः. द्वितीयस्य किमपि न कार्यम् अस्ति अत्र, यतोहि प्रथमः सैकः इति अस्ति, राशि स्यातामेवम् इति अनन्तरं जायते, अतः तत्र अत्र किमपि न कर्तव्यम्. अष्टगुणितघनः एव द्वितीयः. यदि प्रथमः तु एतादृश अङ्कः अस्ति, द्वितीयः एतादृश अङ्कः अस्ति, तर्हि तथापि मूलप्रश्नः कः, अङ्कयोः वर्गयोगव्येकः, वर्गयोगः व्येकः, वर्गवियोगः व्येकः, तौ द्वौ अपि पुनः वर्गाङ्कौ एव भवतः. यदि कथम् एतद् भवति, इष्टम् एकम् इति स्वीकुर्मः, अत्र प्रथमाङ्कः कः, य तु एकमेव, अतः चतुरुद्धृत एकं तु एकमेव, अतः अष्ट अनन्तरम् एकं, तयोः योगः एव क प्रथमाङ्कः नव इति.
द्वितीयः कः इत्युक्ते एकम् एकस्य घनः अपि एकमेव, अतः केवलम् अष्ट एव. अतः द्वितीयाङ्कः अष्टौ. इदानीं कृतियोगः व्येकः एवं भवति, चतुश्चत्वारिंशदुत्तरशतम्. एतद् वयं जानीमः द्वादशवर्गः इति. कृतिवियोगः व्येकः षोडश आगच्छति. षोडश अपि वयं जानीमः चत्वारि इत्यस्य वर्गः. अतः एतौ द्वौ पुनः अपि वर्गाङ्कौ भवतः इति द्वितीयम् एकं वस्तुतः तृतीयं समाधानं, यतोहि तत्रापि इतोपि एकम् अस्ति प्रथमश्लोके प्रथमसन्दर्भे एव. अत्र मुख्यं किम् इति वदामि, सैको राशि स्यातामेवं व्यक्ते अथवा अव्यक्ते इति अतीव मुख्यम् अत्र मया एवं पृथक् लिखितम्. व्यक्ते अथवा अव्यक्ते इत्युक्ते एवम् इष्टम् एकं द्वे किमपि कल्पयित्वा ततः एवं साक्षात् राशिः आनीयते, राशिद्वयम् आनीयते चेत् कार्यं करोति इति अस्माभिः बहुधा दृष्टम्. किन्तु अव्यक्ते अपि कार्यं करोति, यदि केवलं यकाररूपमेव तत्र स्थाप्यते, ततः यदि वर्गयोगः व्येकः गण्यते, वर्गवियोगः व्येकः अपि आनीयते, तर्हि तदा अपि एतौ अङ्कौ वर्गाङ्कौ एव मूलप्रदौ एव इति अस्माभिः तत्र प्रदर्शयितुं शक्यते. तद् न प्रदर्शितम् अत्र. किन्तु अव्यक्ते अपि, अव्यक्ते नाम राशिः नास्ति, इट् इस् आक्चुलि इन् वेरियबल्स्. इवन् इफ् यु टेक् संथिङ्ग् लैक् 8x⁴+1, 8x³ तथा अस्ति चेदपि यदि ततः एव इदं कार्यं क्रियते, तथापि अन्तिम अङ्कः वर्गाङ्कः इति प्रदर्शयितुं शक्यते, द्वितीयाङ्कः अपि वर्गाङ्कः इति प्रदर्शयितुं शक्यते इति वदति. तदेव अतः अव्यक्ते च इति मुख्यम् अस्ति. पूर्वम् आदौ एव अत्र कक्ष्यायाम् आदौ प्रथमद्वितीयकक्ष्यासु मया उक्तं, व्यक्ते इत्युक्ते साक्षात् यत्र राशिः अस्ति, पाटीगणितम् इति राशिः यत्र अस्ति, प्रक्रिया यत्र अस्ति, साक्षात् अङ्कानाम् एव गणना क्रियते, अङ्कान् उपयुज्य कार्यं क्रियते, व्यक्तगणितम् इति तद्भवति. अव्यक्तं तु तत्र साक्षात् अङ्कः नास्ति, इट् इस् एन् अन्नोन् नम्बर् इति वा चिन्तयितुं शक्यते. इट्स् अ वेरियबल् अव्यक्तम्. अव्यक्तं नाम केवलं एक्स् वै अपि एव अव्यक्तम् इति नास्ति, 3x+5 अपि अव्यक्तमेव. यतोहि तत्र यावत्पर्यन्तम् अज्ञातम् अस्ति, अज्ञातम् अङ्कं तथैव अस्ति, वयं न जानीमः, तावत्पर्यन्तं तु अङ्कस्य मूल्यं किम् इति न ज्ञायते. अतः तत्सर्वमपि अव्यक्तमेव. अस्तु, अतः तावदेव अत्र. संक्षेपरूपेण वक्तव्यं चेत् एवमस्ति, अत्र एका समस्या, का सा समस्या, राशिद्वयम् अस्माभिः वक्तव्यं, कीदृशराशिद्वयं वक्तव्यं, तयोः ययोः कृतिवियोगः व्येकः अपि वर्गाङ्कः, कृतियोगः व्येकः अपि वर्गाङ्कः भवेत्. वर्गाङ्कः इत्यनेन भिन्नवर्गाङ्कः अपि अधिक्रियते, अभिन्नवर्गाङ्कः अपि अधिक्रियते. एवं राशिद्वयम् अस्माभिः आनेतव्यं. कथम् एतत् सम्भवति इत्युक्ते, तत्र वस्तुतः त्रीणि उत्तराणि, त्रिविध उत्तरं ददाति सः. प्रथमं तु इष्टकृतिरष्टगुणिता व्येका दलिता विभाजितेष्टेन एकः स्यात् इति, एवम् एकः स्यात् एतादृश क इति यदुक्तं मया, तथा एकः स्यात्, ततः परं पुनः क यत् प्राप्तं तस्य कृतिः दलिता सैका अस्ति चेत् द्वितीयः राशिः प्राप्यते. एवं राशिद्वयम् आनीयते चेत् तस्य प्रश्नस्य उत्तरं भवति. इतोपि एकम् उत्तरम् अत्र ददाति, तत् किम् इति भवद्भिः वक्तव्यम्. तत्र रूपम् इत्युक्ते एकम्,
अभिन्नाङ्कः एकः इति चिन्तनीयं. द्वितीयसमाधानम् अस्मिन् अर्धे अस्ति. अनन्तरम् अत्र तु राशिं साक्षात् स्थापयित्वा अस्माभिः दृष्टं. तृतीयम् उत्तरं वदति इष्टस्य वर्गवर्गो घनश्च इति. यदि अष्टगुणित इष्टस्य वर्गवर्गः सैकः प्रथमः अङ्कः अस्ति, अष्टगुणितः इष्टघनः द्वितीयः अङ्कः अस्ति, तर्हि तयोः कृतियोगः व्येकः, कृतिभेदः व्येकः, एतौ अङ्कौ द्वौ अपि पुनः वर्गाङ्कौ एव भवतः. एतद् न केवलं व्यक्ते अपि च अव्यक्ते, पूर्वमपि वस्तुतः पूर्वमपि यदुक्तं तदपि अव्यक्ते कार्यं करोत्येव इति भास्कराचार्यस्य अत्र उत्तरम् अस्तु. तावदेव अत्र समाप्यते. संशयः अस्ति चेत् प्रष्टुम् अर्हन्ति. मम अस्ति एकः प्रश्नः तत्र. इत्युक्ते त्रीणि एव समाधानानि उत्तराणि सन्ति वा अथवा इन्फिनिट् सोल्यूशन्स् सन्ति वा? मया अपि चिन्त्यमानम् अस्ति, इतोपि अधिक उत्तराणि स्युः इति अहं चिन्तयामि, किन्तु कथम् एतस्य उत्तरं समाधानं दातव्यम् इति साक्षात् अहं न जानामि. यतोहि अत्र तु कथम् अस्तु, तत्रैव प्रश्नः समुदेति, अस्तु एतावत्पर्यन्तं बहु उक्तं, कथम् एतत् प्राप्तम् इति. तदेव, तदपि मम, तदेव खलु इदानीम् अस्तु एतद् उक्तम्, एतस्य कृतियोगः व्येकः, कृतिभेदः व्येकः, तत्सर्वमपि वि केन् वेरिफै, तद् पुनः वर्गाङ्कः एव भवति, ओके. किन्तु कथम् एतत् कथं प्राप्तम् इत्येव प्रश्नः. आम्, आकाशात् पतितमेव आगच्छति अत्र. तदेव अत्र एतद् उक्तं, पाश्चात्यैः एतद् उच्यते, किं भवद्भिः किमपि न ज्ञायते, उपपत्तिः न ज्ञायते, यु डोण्ट् नो प्रूफ् मेथडालजि, तथा नास्ति. अस्माकं ग्रन्थेषु किम् अस्ति, ग्रन्थाः संक्षेपरूपेण लिख्यन्ते, अतः अन्ततो गत्वा यद् प्राप्तं तदेव प्रदर्शयन्ति. तत्सर्वम् अनन्तरं कथं प्राप्तम् इत्यादिकं मूलग्रन्थेषु न भवति, किन्तु व्याख्यानेषु सन्ति, बहुशः सन्ति. अत्र तु क्रियाक्रमकर्याम् एतस्य कथं प्राप्तम् एतद् इति विवरणं दत्तं वा इति समग्रं न पठितं मया, किञ्चित् पठ्यमानमस्ति. किन्तु यद् प्रसिद्धपुस्तकम् अत्र अस्ति, एतद् क्षम्यताम् अत्रैव प्रदर्शयितुं शक्यते, एतद् प्रसिद्धपुस्तकम् अस्ति खलु, अत्र तु एतत् कथम् उत्पन्नं स्यात् इति उपपत्तिरूपेण दत्तं, प्रदर्शितम् अस्ति. अहं तद् यदा सञ्चिकां प्रेषयामि तदपि योजयित्वा प्रेषयामि, एतत् कथं सम्भवेत् इति. इत्युक्ते एकं तु ए प्लस् वन्, अपरं तु बि इति यदि स्वीक्रियते, तर्हि अयम् अङ्कः अथवा अङ्कद्वयं यदि वर्गाङ्कः भवेत्, स्क्वयर् भवेत्, तर्हि किं करणीयम् इति किञ्चित् अत्र प्रदर्शितम् अस्ति. इतः ज्ञायते ओ एतद् शक्यते इति. अतः एतद्द्वारा अन्यत् किमपि अत्र स्थापयितुं शक्यते वा? स्थापयितुं शक्यते चेत् अन्य उत्तराणि, अन्यसमाधानानि अपि प्राप्तुं शक्नुमः इत्येव भासते. किन्तु अस्य उत्तरं स्पष्टतया अहं न जानामि, किन्तु मम मनसि यदस्ति तद् तु इतोपि अधिकसमाधानानि स्युः. इन्फिनिट् सोल्यूशन्स् अस्ति वा तदपि द्रष्टव्यं, किन्तु अधुना तस्य उत्तरं न ज्ञातं मया, न ज्ञायते. तर्हि आचार्य मनसि किम् अस्ति इति ज्ञातुं न शक्नुमः खलु? सत्यं, कदाचित् तद्भवति, किन्तु सामान्यतया अत्र कथमस्ति इत्युक्ते, यदि तस्य एव शिष्येण किमपि व्याख्यानरूपेण लिखितं तर्हि ओ तस्य मनसि एतदेव आसीत् इति वयं ज्ञातुं शक्नुमः. किन्तु अत्र यद्यदस्ति वयं पश्यामः, उदाहरणनिमित्तं क्रियाक्रमकरी वा भवतु अथवा बुद्धिविलासिनी वा भवतु, तत्र सर्वत्र तस्य साक्षात् शिष्यैः न लिखितम् एतत् सर्वम्, अतः तेषां मतानुगुणं यदस्ति इति वयं ज्ञातुं शक्नुमः. किन्तु अत्र किम् अस्ति सामान्यतया अस्माकं परम्परासु इत्युक्ते, ग्रन्थरचना तु वास्तविकरूपं तेषां तु स्वाध्यायः एव प्रयोजनम् इति नास्ति.
उदाहरणं वदामि, अष्टाध्यायीं स्वीकुर्मः, यदि केवलम् अष्टाध्यायी दीयते हस्ते, समग्रं कण्ठस्थीकृतं, ततः किं ज्ञातुं शक्यते वा चेत् न ज्ञातुं शक्यते। महाभाष्यम् अस्ति चेत् अपि कश्चन बोधयति चेत् अत्र षष्ठी, बहुत्र किं भवति, षष्ठीविभक्तिः अपि भवति, पञ्चमीविभक्तिः समानरूपमेव भवति, तत्र न न अत्र पञ्चमी नास्ति षष्ठी एव इति स्वीकर्तव्यं। कथम् एतद् ज्ञायते? भाष्यात् ज्ञायते, प्रायः भाष्ये अपि सर्वं न स्यात्, अतः परम्परानुगतमेव। अतः एते ग्रन्थाः कथं लिखिताः, किमुद्दिश्य अथवा किं मनसि कृत्वा, मनसि कृत्य लिखिताः इत्युक्ते, मोर् लैक् सम् कैण्ड् आफ् बेसिक् हेण्ड् रेफरेन्स् इत्युक्ते, किञ्चित् अत्र यद् अस्माभिः चिन्तितम् अत्र प्रदर्शितं, तद् वयम् अत्र किञ्चित् स्थापयामः, लिखामः। किन्तु शेषः कथं ज्ञातव्यः, शेषः विषयः इत्युक्ते परम्परानुसारं ज्ञातव्यः इत्येव तेषां सर्वत्र, सर्वेषु अपि शास्त्रेषु तथा अस्ति, गणिते अपि तथा अस्ति। अतः यथा यद् भवता उच्यते तदहम् अङ्गीकरोमि, यदि सा परम्परा लुप्ता तर्हि तस्य मनसि किं स्यात् आशयः, क्षम्यताम्, आशयः कः स्यात्, साक्षात् आशयः कः स्यात् इत्यस्य अवगमने क्लेशः भवति, लोपः भवति, तदस्ति एव। तद् यतोहि तेषां आधुनिकरीत्या यथा अस्माभिः प्रदर्श्यते तादृशग्रन्थरचना केनापि न लिखिता, कैश्चित् लिखितं यथा क्रियाक्रमकरी तथा अस्ति इति अहं भावयामि, यतोहि तत्र बहु सूक्ष्मसूक्ष्मतया तत्र लिखितमस्ति, एव्रि स्टेप्, आल्मोस्ट् एव्रि स्टेप् हि रैट्स्। अतः कानिचन व्याख्यानानि तथा सन्ति, किन्तु आर्यभटीयम्, आर्यभटीयं पश्यन्तु, तद् तु भास्कराचार्यः एव अतीव उत्तमः इतिवद् भासते। आर्यभटीये सूत्रवदस्ति सर्वम्, अतीव कष्टम् अवगन्तुम्, अतः दीर्घदीर्घतरव्याख्यानैः एव अवगन्तुं शक्यते, तथा अस्ति स्थितिः। तेषां पद्धतिः तथा आसीत्, तावदेव, वयं किमपि अन्यथा कर्तुं न शक्नुमः। धन्यवादः। अपि च इदानीं गृहपाठविषये, इत्युक्ते इदानीं समाधानद्वयं वर्गे पाठितम्, अन्यम् अस्माभिः किम् इति वक्तव्यं खलु? अस्तु, तां तां तावदेव, तत् केव अतीव सरलमेव, तत् किम् अस्ति, क किम् अस्ति, ख किम् अस्ति इति लिखित्वा, इष्टं तत्रापि इष्टम् अस्ति, इट्स् आल्सो ए पारामेट्रिक् सोल्यूशन् एव, इष्टम् एकं स्थापयित्वा तत् कार्यं करोति वा, द्वयोः वर्गः व्येकः, द्वयोः न वर्ग वर्गयोगः व्येकः, वर्गभेदः व्येकः, एतौ द्वौ अपि वर्गाङ्कौ स्तः वा इति एतस्मात् अर्थात् प्रदर्शनीयं, तावदेव। न तत् किमर्थं कृतम् इत्युक्ते किञ्चित् चिन्तनं प्रवर्तेत, तावदेव, अन्यत् किमपि नास्ति। एषा जो एषा अस्ति का वर्ग, ख वर्ग च योजितः, अनन्तरं व्येकः अथवा योजितः, न न क स्क्वेर् मैनस् ख स्क्वेर् व्येकः, सत्यं, तत्र किं महत्वम् अस्ति? न न किमर्थम् अयमेव प्रश्नः उद्भावितः इति भवत्याः प्रश्नः, तस्य उत्तरं सामान्यतया अत्र तु क्रियाक्रमकर्याम् अस्ति वा इति मया द्रष्टव्यं, किन्तु सामान्यतया एतैः कुत्रचित् खगोलशास्त्रे तादृशसन्दर्भः यदि यदि उद्भवति तादृशविषयाणां समाधानम् अत्र गणितभागे दीयते, सामान्यतया तदेव मया लक्षितम् एतावत्पर्यन्तं। यथा इष्टकर्म इति एकम् आसीत् पूर्वम्, इष्टकर्म, अनन्तरं व्यस्तविधिः, तत्सर्वं तत्र तु, अनन्तरं पूर्वं शून्यकर्माष्टकं, परिकर्माष्टकम् इति, तत्रापि सर्वत्रापि क्रियाक्रमकर्यां किं लिखितम् इत्युक्ते, अस्यापि ग्रहगणिते महान् उपयोगः, अस्यापि ग्रहगणिते महान् उपयोगः इति। अतः तद्वत्
एतादृशस्य ए स्क्वयर् प्लस् बि स्क्वयर् मैनस् वन् ए स्क्वयर् मैनस् बि स्क्वयर् मैनस् वन् इति अङ्कद्वयस्य वर्गाङ्कौ भवतः इत्यस्य खगोलशास्त्रे किमपि मुख्यत्वं स्यात् इति मम ऊहा. यतोहि एते सर्वेपि गणकाः ते प्रायशः महावीराचार्यम् एकं त्यक्त्वा अन्ये प्रायशः सर्वेपि न गणकाः, दे आर् नाट्, यु केनाट् काल् देम् एस् एक्चुअल् जस्ट् मेथमेटिशियन्स्, तथा ना सन्ते. खगोलशास्त्र शास्त्रज्ञाः एव, प्रैमरिलि अस्ट्रानमर्स्. तत्र यद् उपयुक्तं गणितं तद्विषये दीर्घचिन्तनं कृतं तैः तावदेव. अतः मम ऊहा एवमस्ति, किन्तु कुत्रचित् यदि साक्षात् उत्तरं प्राप्यते मया अनन्तरम् अहं वक्ष्यामि. अवश्यं, धन्यवादः. तर्हि एतानि सर्वाणि प्राक्टिकल् क्वेश्चन्स् इति सत्यम्. अत एव अत्र इतोपि अधिकं बहु वक्तव्यम् अस्माकं गणितविषये. यदि सी के राजुवर्यस्य दृश्यांशाः दृष्टाः, सः सर्वदा तथैव वदन् अस्ति. इदानीं ब्यूटि आफ् मेथमेटिक्स् तत्सर्वं तैः क्रियमाणम् अस्ति, किन्तु सामान्यजनेभ्यः तत्सर्वं न अपेक्ष्यते. येषाम् अधिक इच्छा अस्ति ते कुर्वन्तु नाम फार्मल् मेथमेटिक्स् वा अन्यत् किमपि. सामान्यजनैः किमर्थं गणितम् इत्युक्ते दैनन्दिनव्यवहारे, दैनन्दिनव्यवहारः तु अत्र अस्माकं दैनन्दिनव्यवहारे प्रायशः परिकर्माष्टकमपि न प्रयुज्यते. योगः, वियोगः, गुणनं, भागहारः तावदेव अस्ति प्रायशः बहूनां जीवने. किन्तु अत्र तेषां दैनन्दिनव्यवहारे पञ्चाङ्गस्य गणनं कर्तव्यम् अस्ति, तद् बहु मुख्यम्. यतोहि ऋतूनां गणना कर्तव्या, मुहूर्त तिथि, मुहूर्तनक्षत्र, वासर, योगकरणादीनां गणना कर्तव्या. पञ्चाङ्गं तु अतीव मुख्यमस्ति, न केवलं ऋतूनां विषये, अपि च कृषिकर्मविषये, अनन्तरं कर्मानुष्ठानविषये तत्सर्वम्. अनन्तरं यत्र सागर यात्रा आसीत्, नेविगेशन् इति वक्तुं शक्यते, तन्निमित्तमपि मुख्यमस्ति पञ्चाङ्गं. यतोहि कुत्र गच्छन्तः स्मः, कस्यां दिशायां गच्छन्तः स्मः, एतत् सर्वं बहु मुख्यं. तत्सर्वम् अत्र सम्बद्धम् अस्ति, पञ्चाङ्गस्य सम्बन्धः अस्ति तत्र. अतः तन्निमित्तं, यतोहि तत् सर्वं सम्यक् अस्ति चेदेव जीवनं, प्रतिदिनजीवनं सम्यक् भवति, देशस्य समृद्धिः तदा एव भवति. तन्निमित्तं तैः यत् कर्तुम् आरब्धं तदेव सम्यक् समापितम्. समापितं नाम एतत् कृतम्, अनन्तरं तस्य परिष्कारः कृतः, तत्सर्वं वर्तते. अतः फुल्ली ओन्ली प्राक्टिकल् तावदेव. अतः एव अत्र इदानीं वदन् अस्मि, अभियन्तारः इतः बहवः सन्ति इति चेत् एतत् मुख्यं कारणम् अस्ति. दिस् प्योर् सैन्स्, प्योर् इति, अग्रे किमपि नास्ति चेदपि वयं कुर्मः इति, तत्रापि किमपि नासीत्. अधुना एव 200 वर्षेभ्यः तद् बहु जातम् अस्ति पाश्चात्यगणिते, मेथमेटिक्स् अपि. तावत्पर्यन्तं तत्रापि अधिकतया यद् दैनन्दिनजीवने, कथञ्चित् दैनन्दिनजीवने नाम यदि अहम् अद्य बुधः कुत्र अस्ति इति ज्ञातुम् इच्छामि वा इति चेत् प्रायः नेच्छामि, किन्तु पञ्चाङ्गम् अहं निश्चयेन आनयामि, तस्य दर्शनं भवति, तदनुगुणं किमपि करोमि इति. अतः तस्य गणनायां तद् उपयोगी भवति इति तथा. गणितं तु न केवलम् अत्र, अपि च अन्य क्षेत्रव्यवहारे सर्वत्रापि. महावीराचार्यस्य पद्यानि सन्ति, तदहम् अनन्तरं प्रदर्शयामि कुत्र कुत्र गणितस्य प्रयोगः सर्वत्र. त्रिलोकेष्वपि, त्रिलोके अपि गणितस्य प्रयोगः अस्ति इति महान् तस्य महती प्रशंसा तस्य अस्तु. तथा अतः गणितं वा भवतु, यद्वा भवतु, भूमि मापननिमित्तं वा अथवा तत्र वाणिज्यनिमित्तं वा अथवा पञ्चाङ्गनिमित्तं, सङ्गीते साक्षात् प्रयुक्तम् इति नास्ति, किन्तु तत्रापि मैथमेटिकल् थिङ्किङ्ग् अस्ति गणितविषये अपि. फ्रीक्वेन्सि इति पदं न ज्ञातं, किन्तु द्विगुणितम् इत्यादिकं लिखन्ति तत्र, अग्रिमसप्तकस्य स द्विगुणितं भवति इति. अतः तद् यथा उक्तं भवता, यद् व्यावहारिकम् अस्ति तदेव तेषाम् इति सर्वदा. इतोपि एकः विषयः, अतः एव
पर्फेक्ट् सोल्यूशन् इति तैः कदापि न अन्विष्टम्। यदा माधवाचार्येण प्रप्रथमवारं विश्वे अत्र भूमौ एव प्रथमवारं श्रेडि अनन्तश्रेडी अन्विष्टा आविष्कृता इन्फिनिट् सीरीस्, तदानीमपि सः किं वदति, एतत्तु अनन्तम् अस्ति, कदापि एतस्य समाप्तिः न भवति, किन्तु तथापि यावत्पर्यन्तं यावद् सूक्ष्मता यावती सूक्ष्मता अपेक्षते तावत्पर्यन्तं गणना कर्तव्या, तावत् अनन्तरं किम् अस्ति इति चेत् अस्तु अनन्तरं तु भवन्ति एव, किन्तु तथापि ते सर्वे निष्कासनीयाः इति, यु आल्वेस् अप्राक्सिमेट्। अत एतत्तु प्रसिद्धमस्ति आसन्नसङ्ख्या इति पै वेल्यू आर्यभटेन उक्तम्, अनन्तरं सविशेषः इति शुल्भसूत्रे अस्ति पै वेल्यू, सविशेषः नाम एतत्तु पर्फेक्ट् नास्ति कदापि न भवति अपि, यावत्पर्यन्तम् अस्माभिः कर्तुं शक्यते तावद् व्यावहारिकम् अस्ति चेत् स्वीकुर्मः इति तथा। अतः सा दृष्टिः सर्वत्र दृश्यते, वयं कुर्मः यावत्पर्यन्तम् आवश्यकं तावत्पर्यन्तं कुर्मः, यथा शक्ति कुर्मः, अनन्तरम् अग्रे कश्चन आगत्य तस्य इतोपि सुसूक्ष्मतया परिष्कारं कर्तुं यदि समर्थः कुर्वन्तु करोतु नाम तथा। सो इट् इस् अ वेरि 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 प्राक्टिकल् अप्रोच्, नो ऐडियलिस्टिक् थिङ्ग्स् किमपि तथा नास्ति। अतः एव तैः किम् उक्तम् इत्युक्ते, यथा जीवशास्त्रं स्यात् रसायनशास्त्रं स्यात् तथैव गणितशास्त्रमपि, इट् इस् प्रोन् टु ह्यूमन् एरर् तथा। धन्यवादः। अस्तु, धन्यवादः महोदय, स्वागतम्। अस्तु, अग्रे अग्रे किम् अस्ति, अग्रे एतद् अधुना क्वाड्राटिक् इक्वेशन्स् इति अस्माभिः यद् व्यवह्रियते तदस्ति अग्रे, अग्रिमकक्षायां तत् द्रक्ष्यामः। अस्तु, नमस्ते नमस्ते नमस्ते।